श्री तुलसीदेवी अष्टोत्तर शतनामावली। ॐ श्री तुलसीदेव्यै नमः। ॐ श्री सुख्यै नमः। ॐ श्री भद्रायै नमः। ॐ श्री मनोज्ञनपल्लवयै नमः। ॐ पुरन्दरसतिपूज्यायै नमः। ॐ पुण्यदायै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ ज्ञानविज्ञानजनन्यै नमः। ॐ तत्त्वज्ञानप्रियायै नमः। ॐ जानकी दुःखशमन्यै नमः। ॐ जनार्दनप्रियायै नमः। ॐ सर्वकल्मषसंहर्यै नमः। ॐ स्मरकोटिसमप्रभायै नमः। ॐ पाञ्चालिपूज्यचरणायै नमः। ॐ पापारण्यधवनलायै नमः। ॐ कामितार्थप्रदायै नमः। ॐ गौरीशारदसंसेवितायै नमः। ॐ वन्दारुजनमन्दरायै नमः। ॐ निलम्पभरणशक्तयै नमः। ॐ लक्ष्मीचन्द्रसहोदर्यै नमः। ॐ सनकादिमुनिध्येयायै नमः। ॐ कृष्णानन्दजनित्र्यै नमः। ॐ चिदानन्दस्वरूपिण्यै नमः। ॐ नारायण्यै नमः। ॐ सत्यरूपायै नमः। ॐ मायातीतायै नमः। ॐ महेश्वर्यै नमः। ॐ वदनच्च विनुर्दूतराकपूर्णनिशाकरायै नमः। ॐ रोचनपङ्कतिलकलसन्निटलबासुरायै नमः। ॐ शुभप्रदायै नमः। ॐ शुद्धायै नमः। ॐ पल्लवोष्टै नमः। ॐ पद्ममुख्यै नमः। ॐ पुल्लपद्मदलेक्षणायै नमः। ॐ चाम्पेयकलिकाकरनासा नमः। ॐ दण्डविराजितायै नमः। ॐ मन्दस्मितायै नमः। ॐ मञ्जुलाङ्ग्यै नमः। ॐ माधवप्रियाभामिन्यै नमः। ॐ माणिक्यकङ्कलधरायै नमः। ॐ मणिकुण्डलमण्डितायै नमः। ॐ इन्द्रसम्पत्कर्यै नमः। ॐ शक्त्यै नमः। ॐ इन्द्रगोपनीवांशकायै नमः। ॐ क्षीराब्धितनयायै नमः। ॐ क्षीरसागरसंक्षीवायै नमः। ॐ शान्तिकान्तिगुणोपेतायै नमः। ॐ बृन्दानुगुणसम्पत्रै नमः। ॐ पूतात्मिकायै नमः। ॐ पूतनादिस्वरूपिण्यै नमः। ॐ योगध्येयायै नमः। ॐ योगानन्दपदायै नमः। ॐ चतुर्वर्गप्रदाय नमः। ॐ चातुर्वर्णैकपावनायै नमः। ॐ त्रिलोकजनन्यै नमः। ॐ ग्रहमेधिसमाराध्यायै नमः। ॐ सदानाङ्गनपावनायै नमः। ॐ मुनीन्द्रहृदयवासायै नमः। ॐ मूलप्रकृतिसञ्ज्ञिकायै नमः। ॐ ब्रह्मरूपिण्यै नमः। ॐ परं ज्योतिष्यै नमः। ॐ अवाजनसगोचरायै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ पञ्चकलात्मिकायै नमः। ॐ योगायै नमः। ॐ अच्युतायै नमः। ॐ यज्ञरूपिण्यै नमः। ॐ संसारदुःखशमन्यै नमः। ॐ सृष्टिस्थित्यन्तकारिण्यै नमः। ॐ सर्वप्रपञ्चनिर्मात्रै नमः। ॐ वैष्णव्यै नमः। ॐ मधुरस्वरूपायै नमः। ॐ नितरीश्वरायै नमः। ॐ निर्गुणायै नित्यायै नमः। ॐ निराटङ्कायै नमः। ॐ दिनजनपालनतत्परायै नमः। ॐ रणतिङ्किनिकाजालरत्नकाञ्चीलसत्कटायै नमः। ॐ चलन्मञ्जीरचरणायै नमः। ॐ चतुरानसेवितायै नमः। ॐ अहोरात्रिकारिण्यै नमः। ॐ मुक्ताहारभराक्रान्तायै नमः। ॐ मुद्रिकारत्नभासुरायै नमः। ॐ सिद्धिप्रदायै नमः। ॐ अमलायै कमलायै नमः। ॐ लोकसुन्दर्यै नमः। ॐ हेमकुम्भकुचद्वयायै नमः। ॐ लसितकुम्भचद्वयायै नमः। ॐ चञ्चलायै लक्ष्मै नमः। ॐ श्रीकृष्णप्रियायै नमः। ॐ रामप्रियायै नमः। ॐ विष्णुप्रियायै नमः। ॐ शाङ्कर्यै नमः। ॐ शिवशङ्कर्यै नमः। ॐ तुलस्यै नमः। ॐ कुन्दकुण्मलरदनायै नमः। ॐ पक्वबिम्बोष्यै नमः। ॐ सरश्चन्द्रिकायै नमः। ॐ चाम्पेयनासिकायै नमः। ॐ कम्बुसुन्दरगलायै नमः। ॐ तटिल्लताङ्ग्यै नमः। ॐ मत्तबन्धुरकुन्तलायै नमः। ॐ नक्षत्रनिबानकायै नमः। ॐ रम्बानिबोरुयुग्मायै नमः। ॐ सैकतश्रोण्यै नमः। ॐ मदखन्दीरवमध्यायै नमः। ॐ किरवाण्यै नमः। ॐ श्रीमहातुलसीदेव्यै नमः। इति श्रीतुलसीदेवी अष्टोत्तरशतनामावली सम्पूर्णम्।